त्यक्तेन भुञ्जीथाः मा गृधः कस्यचित् धनम् इति। योऽयम् उपदेशः तेन दत्तः तस्मिन् उपदेशे कश्चन भागः वर्तते मा गृधः कस्यचित् धनम् इति। तदेव अनेन इदानीं कृतम्। यद्यपि दैत्याः बहवः आसन्, दैत्येभ्यः रक्षणम् आवश्यकमासीत् स्वयंभो मनोः। तदानीम् अयं किं कृतवान्? भगवन्तमेव प्रार्थितवान्, भगवन्तमेव पुत्रत्वेन स्वीकृतवान्, तमेव प्रार्थितवान्। कुतः? अस्याम् उपनिषदि तदेव उक्तं मा गृधः कस्यचित् धनम्। अभयाख्यं यद्धनं वर्तते तत् प्रमुखं धनम् इदानीं जगति सर्वैः अपेक्षमाणं वर्तते। अभयाख्यं धनं तद्धनं येन दत्तं? भगवता एव दत्तम्। अतः दैत्यान् सर्वान् भगवान् किं कृतवान्? प्रति ईशावास्य उपनिषत् उपदिदेश। अतः याज्ञीय उपनिषत् इति नाम्ना इयम् उपनिषत् प्रसिद्धिं गता। कुतः? यज्ञनामक भगवतः स्तुतिरूपा वर्तते इयम् उपनिषद् यतः। अतः ईशावास्य उपनिषदः अपरं नामधेयमस्ति याज्ञीय मंत्रोपनिषद इति। इति आरंभे यज्ञनामक भगवतः प्रादुर्भाव विषये किंचित् उक्त्वा अनन्तरं पुनः कथा निरूप्यते मया। कर्दम प्रजापतेः नवकन्याः प्रसूताः प्रजज्ञिरे इत्युक्तम्। तासु अनन्या वर्तते अनसूया देवी, याम् अत्र मुनिः उवाह। त्रिमूर्तयस्तु आराधिताः अनेन अत्रिणा मुनिना। घोरेण तपसा अत्रिमहर्षिणा आराधितः अयं विष्णुः सन्तुष्टश्च प्रादुर्भूव। न केवलं साक्षात् विष्णुः तत्र आगतः, विष्णुः ब्रह्मा एवं शिवः इति। अनन्तरम् अत्र सर्वत्र लोके यथा प्रसिद्धिर्वर्तते तथा न इति वक्तुम् इदानीम् अहं प्रवृत्तः। यद्यपि भागवते सुस्पष्टम् अत्र उक्तमस्ति, यदा भगवान् विष्णुरागतः स्वकीयमेव अत्रिमुनेः स्वकीयमेव भगवान् विष्णुः दत्तवान्। अतः दत्त इति नामधेयं तस्य। अत्रिपुत्रः, अत्रेः अपत्यं पुमान् अयम्, अतः आत्रेयः। एवञ्च दत्त प्लस् आत्रेयः दत्तात्रेयः इति मुनिरूपं स्वीचकार साक्षात् विष्णुः इति भागवते स्पष्टं वर्तते। अनन्तरं ब्रह्मणः अवतारो नास्ति, अतः ब्रह्मणो अंशः वर्तते सोमः, रुद्रांशः दुर्वासाः इत्यादिकं स्फुटतया अत्र प्रतिपद्यते अस्माकं। दत्तं दुर्वाससं सोम आत्मेश ब्रह्म संभवान् इति। अतः न इदानीं यथा प्रसिद्धिरस्ति त्रिमुखः शुनकवाहनः अप्रबुद्धैः कल्पितः कश्चन देवः न दत्तात्रेयः इति मया अत्र वक्तुम् इच्छामि। अनन्तरं पुनः प्रसूतिं, मानवीं प्रसूतिं दक्ष प्रजापतिः उपयेमे। तस्याम् अयं 16 निर्मललोचनाः दुहितृः ससर्ज अयं दक्षः। 13 अदात् यमधर्माय इत्युक्तम्। तासु मूर्तिदेवी इति काचिदासीत्। तस्यां मूर्तिदेव्यां नरनारायणौ समुत्पन्नौ। अयं नरः शेषावतारः भगवदावेशयुक्तः, नारायणः साक्षात् विष्णुः इत्युक्तम्। अत्र विशेषः कः?
अस्य नारायण अवतारस्य विशेषः कः इति इदानीं किञ्चिदिव मया उच्यते। नारायण अवतारस्य अयन्तु महान् विशेषः। बहुकालम् इन्द्रियाणि निगृह्य सहस्रवर्ष पर्यन्तं कथं तपः करणीयम् इति प्रदर्शयितुमेव अयं नारायणः अवततार। तेन च घोरं तपः सः आचरितवान्। तदानीम् इन्द्रः एनं नारायणं विष्णुम् इति अज्ञात्वा स तु इन्द्रः तपः विघ्नार्थम् अत्र आगतवान्। कामेन सहितः सः इन्द्रः अत्र आगत्य तस्य तपसः विघ्नं विधातुं बहुधा प्रयत्नम् आचरितवान्, परन्तु यत्नः साफल्यतां न गतः। तदानीं किं सम्पन्नं तत्र? यद्यपि इन्द्रस्य आशा का? नारायणस्य मनसि कामोद्रेकः भवेत् इति दृष्ट्या अत्र अप्सराभिः साकं सः अत्र आगतवान्। बहुधा यत्नं कृतवान्, सफलतां न गतः। अनन्तरं किं कृतवान् अयं नारायणः? स्व ऊरुप्रदेशादेव काचित् कन्यां सृष्टवान्। सा कन्या भवति उर्वशी इति। भगवत्सन्निधौ किं सञ्जायते इति इदानीं मया उच्यते। भगवतः कामस्य आविर्भावार्थं, कामस्य उद्रेकार्थं भगवत्समीपे अयम् इन्द्रः आगतवान्। ऊर्वशीं दृष्ट्वा स्वयं मन्मथः कामाविष्टः अभवत्। इन्द्रः कामाविष्टः सन् नारायणस्य पादौ गृहीत्वा याचितवान्, इयं कन्या मम देया इति प्रार्थितवान्। अतः भगवत्समीपे आगत्य भगवती कामं प्रचोदयितुं प्रयतितवान् अयम् इन्द्रः स्वयमेव कामाविष्टः सन् ऊर्वशीं स्वीकृत्य ततः प्रस्थितवान्। एवं प्रवृत्तम्। अतः भगवतः नारायणस्य महिमा कथमस्ति इति अस्माभिः ज्ञातव्यम्। अनन्तरं तदर्थम् इदानीं नारायणस्य कथा तत्र उक्तमस्ति। अनन्तरं दक्षप्रजापतेः यागस्य विषयः वर्तते। दक्षाध्वरः इत्येव अत्यन्तं प्रसिद्धिरस्ति। तत्र अयं तु विशेषो वर्तते। अन्ते सतीदेवी ईश्वरं प्रति पृच्छति, मम दक्षः इदानीं यज्ञमाचरति, सर्वे समागताः, सर्वे गच्छन्ति, अतः ममापि तत्र गमनं भवेत्, समेषां बन्धूनां मेलनं तत्र मम भविष्यति, कृपया अनुज्ञां देहि इति प्रार्थितवती। परन्तु शिवः न अनुमतिं दत्तवान्। तदानीम् इयं सतीदेवी पृच्छति, कुतो वा अयं रणव्यामोहः भवताम्? यतः यदा दक्षप्रजापतिः सभां प्रविष्टः उत्थाय सर्वैः माननं तत्कृते दत्तमस्ति। तदानीं भवद्भिरपि देयमासीत्, कुतः मानं न दत्तं? यद्यपि स तु गुरुः। अर्थात् कन्याप्रदातायः वर्तते, सः गुरुत्वेन अभिधीयते। एवञ्च सः गुरुः भवति। किञ्चिदिव तदानीम् उत्थाय यदि गौरवं माननं यदि दीयते तर्हि इयम् अवस्था न आगच्छति इति सतीदेवी वदति। तत्र कारणं किम् इत्येव पृष्टवती सा। तदानीं शिवः साक्षात् एतत् सर्वम् उक्तवान्।
शिवः अयन्तु अत्यन्तं प्रसिद्धः श्लोकः वर्तते। यद्यपि शिवं प्रति अहं नमस्कर्तुम् उद्युक्तवान्, परन्तु तत्र नमस्कारः सर्वैः कुतः क्रियते इत्यंशः तदानीं शिवेन निरूपितो वर्तते। स तु शिवः तदानीं वदति, गुहाशयायैव न देहमानिने, ब्राह्मणेषु परस्परं माननं देयं नमस्कारः करणीयः इति वर्तते। न केवलं ब्राह्मणानां नमस्कारः इति नास्ति, समेषां जनानां नमस्कारः क्रियते। या गौः वर्तते तां नमस्कुर्मः वयम्, अश्वत्थवृक्षं प्रति गत्वा वयं नमस्कुर्मः। सर्वत्रापि अस्माकं नमनं युज्यते एव। एवञ्चेत् दक्षप्रजापतिं प्रति नमस्कारः कुतो न विहितः इति प्रश्ने तदानीं शिवः इदमेव उत्तरं ददाति, यद्यपि अस्माकं नमस्कारः कस्य भवति, इदानीं गां प्रति नमस्कुर्मः, कुतः? गवि भगवान् वर्तते, सर्वेषां देवतानां सन्निधिरस्ति, साक्षात् विष्णुः गविस्थितः इति दृष्ट्या अस्माभिः नमनं क्रियते। अश्वत्थवृक्षस्य नमनं कुतः क्रियते? तत्रापि भगवान् नारायणः वर्तते इति दृष्ट्या नमस्कारः क्रियते। एवञ्चेत् सर्वत्रापि अंतर्यामी यः वर्तते तमुद्दिश्य एव परस्परं नमनादिकं क्रियते अस्माभिः। यद्यपि दक्ष प्रजापतिं दृष्ट्वा मयापि नमनं कर्तुम् अहमपि उद्युक्तवान्, परन्तु तन्मनसि रागः अर्थात् रजोगुणः पूरितः, तत्र भगवान् न तिष्ठति। अतः यत्र भगवान् न तिष्ठति, भगवदवस्थानं यत्र न भवति, तत्र कथं वा नमनं करणीयम् इति विचिन्त्य न नमस्कारम् उत्थाय कृतवान्। मनसा एव नमस्कारं विहितवान् भगवन्तं प्रति। पार्श्वे साक्षात् चतुर्मुख ब्रह्मा आसीत्, तदन्तः साक्षात् भगवान् विलसति स्म तं प्रत्येव। तदानीं मनसा अहं तं प्रत्येव नमस्कारं विहितवान्। अतः उत्थाय पुनः शिवं प्रति नमस्कारं न कृतवान्। यदि अहंकाराविष्टं पुरुषं प्रति यदि नमनं क्रियते, तर्हि नमनकर्ता यः वर्तते सः अशुद्धो भवति इति शास्त्रवचनं वर्तते। अतः मया नमस्कारः न विहितः इति रुद्रः सतीदेवीं प्रति समाददति। न केवलं सतीदेवीम् उद्दिश्य सः वदति, अस्मान् सर्वान् उद्दिश्य शिवस्य अयम् उपदेशो वर्तते। अतः परस्परं वन्दनकरणे एतद् अस्माभिः आलोचनीयं। व्यक्तिं पुरस्कृत्य, पुरुषं पुरस्कृत्य, स्त्रीं वा पुरस्कृत्य अस्माभिः नमनं न क्रियते, अथवा पशूनां पुनः नमनं न। तदन्तर्गताय विष्णवे अयं नमस्कारः इति। एवम् एतदपि उक्तं तत्र। अनन्तरं विशेषरूपेण ध्रुवस्य कथा वर्तते। ध्रुवस्य कथायाम् अयम् अंशः मया उच्यते। पूर्णा कथा नोच्यते अत्र इदानीं। यदा भगवान् वासुदेवः आविर्भूतः, तदानीं ध्रुवः झटिति स्तोतुं प्रारब्धवान्, परन्तु तस्य मुखात् शब्दाः न बहिर्निर्गताः। किं कर्तव्यता मूढः यद्यपि सः ध्रुवः तदानीं साक्षात् भगवान् किमकरोत्? स्वकीय हस्तगतशङ्खायाः स्पर्शनं, शङ्खस्य स्पर्शनं कृतं।
तदानीं झटिति सः श्लोकान् वदति ध्रुवः योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम् इति। अत्र अयन्तु विशेषः वर्तते। प्रसुप्ताम् इमां वाचं प्रेरयति कः? साक्षात् भगवानेव। यद्यपि अस्माकं सिद्धान्तो वर्तते, सर्वैरपि अनुमतः ज्ञातः, इन्द्रियाभिमानी देवताः सन्ति, ताभिः देवताभिः प्रेरणा भवति, अतः इन्द्रियाणि स्वविषयान् प्रति गच्छन्ति। इदानीम् उच्चारणकाले अग्निः वर्तते वाचि, सः तत्त्वाभिमानी देवः इति उच्यते। तस्य प्रेरणेन वाक् प्रसारितो भवति। अनन्तरम् अयं प्रश्नः अवतरते, एवं चेत् अग्निः कथं वदति? तस्य वागिन्द्रियस्य प्रेरकः कः? अनन्तरम् अन्यः कश्चन देवः भवेत्, उत्तरत्र उत्तमः देवः भवेत्, वायुः भवेत्। तस्य वाग्व्यापारस्य प्रेरकः कः? साक्षात् भगवान् एव तस्य वाग्व्यापारस्य प्रेरको वर्तते। अन्ते तत्र एव गच्छामः। एतत् सर्वम् आकलय्य ध्रुवः वदति, योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयति अखिलशक्तिधरस्वधाम्ना। अर्थात् एवं चेत् भगवान् वदति वा न वा? भगवान् अपि वदति। एवञ्च तस्य वागीन्द्रियस्य प्रेरकः कः इति प्रश्नः समागतः। तदानीं ध्रुवः तदपि वदति, सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना। स्वधाम्ना स्वातन्त्र्येण भगवतः सर्वापि शक्तिरस्ति। तस्य भगवतः वागीन्द्रियप्रेरकः अन्यः कश्चन देवः नास्ति, स एव अन्तिमः इति वर्तते। एतदेव उपनिषत्सु वर्णितमस्ति। केनोपनिषत् इति वर्तते, केनेषितं पतति प्रेषितं मनः, केन प्राणः प्रथम प्रैतियुक्तः, केनेषितां वाचमिमां वदन्ति, कश्चक्षुः श्रोत्रं कौवो देवो युनक्ति इत्यादिकं वर्तते। तत्रापि अयमेव प्रश्नः रुद्रेण चतुर्मुखब्रह्माणं प्रति अयमेव प्रश्नः कृतो वर्तते, केनेषितं पतति प्रेषितं मनः इति। तदुत्तरत्वेन साक्षात् चतुर्मुखब्रह्मा अवदत्, किमिति उक्तवान्? चक्षुषश्चक्षुः, तत्र श्रोत्रस्य श्रोत्रम् इति आरम्भं कृत्वा सः उत्तरं दत्तवान्। श्रोत्रस्य श्रोत्रं मनसो मनो यत् वाचोह वाचं सो प्राणस्य प्राणः चक्षुषश्चक्षुः अतिमुच्य धीराः प्रेत्य अस्मान् लोकात् अमृता भवन्ति इति चतुर्मुखब्रह्मण उत्तरं दत्तम्। अत्रापि अयं सूक्ष्मांशः वर्तते। प्रश्नस्तु अयं क्रमः वर्तते, केनेषितं पतति प्रेषितं मनः इति प्रश्नः कृतः। मनसः प्रेरकः कः भवति? सर्वत्र इदं मनः प्रचलति किल, तस्य मनसः प्रेरकः कः इति क्रमेण अयं प्रश्नः रुद्रेण उपस्थापितः। तदानीं किम् उत्तरं दत्तवान्? ब्रह्मा श्रोत्रस्य श्रोत्रं मनसो मनो यत् इति उत्तरं दत्तम्। मनसः प्रेरकः कः इति प्रथमप्रश्नः। अनन्तरं चक्षुषः प्रेरकः कः इति द्वितीयप्रश्नः। इदानीम् उत्तरं कथं देयम्?
मनसः प्रेरकः कः इति प्रथमतः वक्तव्यमासीत्, परन्तु ब्रह्मा वदति श्रोत्रस्य श्रोत्रं मनसो मनो यत् इति उत्तरं दत्तवान्। एवं व्यत्यासः, क्रमव्यत्यासः उपनिषदि कुतः इति प्रश्नः भवति। तस्य इदानीं सर्वत्रापि सर्वेषाम् इन्द्रियाणां प्रेरको वर्तते ऋषिकेशः, सः भगवान् जनार्दनः स एव। परन्तु अत्र क्रमव्यत्यासस्य कारणं किम् इति इत्यवलोकने इदं ज्ञायते अस्माकं। यतः ब्रह्मा वदति शिवं प्रति, इदानीं भवान् मां प्रति प्रश्नं पृच्छति किल, तस्य प्रश्नस्य इदानीं श्रवणं मया क्रियते। कथं मया श्रुतम्, अयं शब्दः श्रुतः किल, कथं भगवत्प्रेरणया इति वक्तुं सः आरम्भे श्रोत्रस्य श्रोत्रम् इति तेन क्रमेण उत्तरं दत्तवान्। अनन्तरं किं कृतवान्, मनसो मनो यत् इति अनन्तरम् उत्तरं मनःप्रेरकत्वं, मनःप्रेरकोऽपि स एव भगवान् इति उत्तरं दत्तवान्। अत्रापि किञ्चित् वैशिष्ट्यम् अस्माकं ज्ञायते। किमिति चेत् प्रश्नकाले केनेषितं पतति प्रेषितं मनः इति मनसः आरम्भे आद्यत्वेन कुतः मनसः ग्रहणम् इति। यतः इदानीं शिवः यद्यपि जानाति, सर्वं जानाति शिवः, स्वतः शिवः एव मनसः प्रेरकः, अवान्तरप्रेरकः शिवः। अथापि केनेषितं पतति प्रेषितं मनः इति मुख्यप्रेरकः कः इति प्रश्नः तस्य। अतः शिवः अन्यत् इन्द्रियं विहाय मनसः प्रथमत्वेन सः उच्चचार उद्घोषणं कृतवान्, केनेषितं पतति प्रेषितं मनः इति। एवं वर्तते। एतत् सर्वं संकलय्य अयं ध्रुवः किमकरोत्, योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिल शक्तिधरस्वधाम्ना अन्यांश्च हस्त चरण श्रवण त्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम् इति। सकलेन्द्रिय प्रेरकः साक्षात् भगवान् एव इति सर्वम् उक्तवान् अयं ध्रुवः। एवञ्च ध्रुवस्य कथा समाप्ता। अनन्तरं मया अन्यः कश्चन विचारः अत्र प्रस्तोतव्यः वर्तते। अस्माकं भागवते मया आरम्भे प्रतिज्ञा कृता, सर्वे विषयाः भागवते निहिताः सन्ति इति। अत्र आधुनिकाः क्लोनिंग सिस्टम इति स्वीकृतवन्तः। तदपि क्लोनिंग सिस्टम तदानीं भागवते एव उल्लिखितम् अस्ति। तदपि कुत्र, वेनः चतुर्थस्कन्धे एव। यदा वेनः मृतिङ्गतः तदा वेनस्य शरीरं गृहीत्वा सा माता सुनीता राक्षसी सा शरीरं कृत्रिमरूपेण सा शरीरं रक्षितवती, बहुकालपर्यन्तं रक्षितवती शरीरम्। अनन्तरं किमभूत्, राज्ये चोरादिभ्यः भयं सञ्जातम्। अतः भृग्वादयः मुनयः पुनः चिन्तिताः, पुनः आलोचनं चक्रुः, कश्चन राजा भवेदेव इति। तदानीं किं कृतवन्तः, साक्षात् वेनस्य शरीरं गृहीत्वा तस्य ऊरुप्रदेशे मथनं कृतवन्तः इत्युक्तं भागवते। ऊरुप्रदेशात् झटिति तदानीं सञ्जातः कश्चन कुब्जः वामनः कृष्णवर्णीयः अरूपी कश्चित् सञ्जातः। अहं किं करोमि इति पृष्टवान्, निषीद इत्युक्तवन्तः। अनन्तरं निषाद जातेः सः मूलपुरुषत्वेन सञ्जातः इत्युच्यते भागवते। एवञ्च कथम् अयं निषादः सञ्जातः इति प्रश्नः।
अतः भागवते किमपि न उच्यते। भागवते सूक्ष्मरूपेण एतावदुच्यते ऊरुप्रदेशस्थितान् ऊरुप्रदेशं ममन्तुः मथनं चक्रुः एते ऋषयः इत्येव उक्तमस्ति, अन्यत् किमपि नोक्तम्। अनन्तरं किम् अभूत्? अयं राजा भवितुं नार्हति इति दृष्ट्या पुनः भुजस्थानं यद्वर्तते तत्र मथनं चक्रुः। तदानीं भुजेभ्यः समुत्पन्नः अयं पृथुचक्रवर्ती इति उच्यते। अर्चिदेवी अपि समुत्पन्ना वर्तते। अयं पृथुः अत्यन्तं स्पृद्रूपी सकलगुणसम्पन्नः, सः पृथुचक्रवर्ती तत्र समुत्पन्नः। मम तु अयम् इदानीं विचारः वर्तते, भुजप्रदेशात् मथनकाले पृथुचक्रवर्ती समुत्पन्नः, ऊरुप्रदेशात् कश्चन निषादः समुत्पन्नः। किमिदं तत्र मथनं नाम किम् इति एतदेव क्लोनिंग सिस्टम् इति इदानीम् अन्विष्टम् अस्ति। यतः क्लोनिंग इत्यस्य अर्थः कः? मनुष्यस्य प्राणिपक्षिणां वा अथवा वृक्षाणां वा जीवकोशान् परिगृह्य तान् संस्कृत्य तद्रूपाणाम् एव मानवपशुपक्षादीनां सर्जनं क्लोनिंग इत्युच्यते। एषा पद्धतिः क्लोनिंग पद्धतिरुदाहृता। क्लोन इति पदं ग्रीक पदम् अस्ति। आङ्ग्लभाषायां क्लान् इति वदन्ति। 1800 क्रिस्तशके जर्मन् देशीयः कश्चित् विज्ञानी हैड्म्यान् गोल्ड् इति वर्तते, प्रथमत्वेन क्लोनिंग पद्धतिम् अन्वेष्टुम् आरब्धवान् इति इतिहासे पठामः। अयं न सफलताङ्गतः। तस्मिन्नेव संशोधनमार्गे प्रवृत्तः अन्यः 10 वर्षानन्तरं हान्स् स्पेमन् इत्यपरः क्लोनिंग संशोधनमध्ये बहुकार्यं कृत्वा देहोपरि विद्यमानैरेव जीवाणुभिः मानवादीं स्रष्टुं शक्यते इति सिद्धान्तं साधारं सः निरूपितवान्। तस्य नोबेल् पारितोषकं लब्धमस्ति। अनेन यदन्विष्टं सोमान्टिक् सेल् न्यूक्लियर् इत्याख्यां नूतनां तान्त्रिकपद्धतिम् आधुनिकाः स्वीकृत्य तत्र अभिवृद्धिं चक्रुः। अनन्तरं क्लोनिंग पद्धतेः संस्करणे वेगः वर्धितः। क्लोनिंग पद्धतौ द्वैविध्यं दृश्यते इदानीं, मालिक्युलर् क्लोनिंग and organism cloning इति। आधुनिकाः विज्ञानिनः पुनः organism cloning system इति यद्वर्तते तदेव अनुसरन्तः सन्ति। इदमेव reproductive cloning इत्युच्यते च। एवञ्च मया किमुच्यते इदानीम्? एतत् सर्वं पूर्वं भागवते सर्वं स्पष्टतया प्रतिपादितमिति। तत् कथमिति उच्यते? मानवानां पशूनाम् उपरि इमामेव पद्धतिम् अनुसरन्तः सन्ति विज्ञानिनः इदानीम्। इदः प्रारभ्य 1980 क्रिस्ताब्दे 1984 मध्ये अजानाम् उपरि अयं प्रयोगः कृतः। स्वरूपाः 8 अजाः समुत्पन्नाः। क्वचित् विशेषता स्यादेव, यतः भिन्नाश्च भिन्नधर्माश्च पदार्थाः निखिला अपि इत्युक्तत्वात् सत्यञ्च अयं विषयः। परन्तु स्थूलदृष्ट्या परिशील्यमाने यः कोऽपि व्यत्यासः येषु 8 अजेषु मध्ये नैव दृश्यते स्म। इममेव क्रममनुसृत्य मानवानां स्वरूपाणां सर्जनमपि शक्यं वर्तते इत्यालोचितवन्तः विज्ञानिनः। सृष्ट्यनन्तरं किं भवति? महाप्रमोदः। एकत्र महाप्रमोदः, अनन्तरम् अपरत्र महाप्रमादः अवश्यं जगति भवति इति विचिन्त्य अमेरिकादिदेशाः सम्भूय क्लोनिंग पद्धतिम् एव ते बहिष्कृतवन्तः। विज्ञानिनः निर्बद्धाः दृढतरं। परन्तु कृषिपद्धत्याम् अयं क्रमः
बहुधा अनुस्रियमाणः दरीदृश्यते। अनेन अस्माकं बहु उपयोगः सञ्जातः। इदानीं एतत् सर्वं पुराणेषु निर्दिष्टम्। कथम् अत्र अनुसृतम् इति कथितुं प्रवृत्तोऽयं जनः इदानीम्। अङ्गराजस्य पुत्रः वेनः यद्यपि वेनयति पीडयति इत्येव वेन इति सार्थक अभिधेयः सः मृतः इति सन्तोषस्थानमेव। क्रूररूपेण जनान् अर्दयति स्म। जनार्दन एव भगवन्तं कृपया सर्वे म्यूट कुर्वन्तु। तदानीं भृग्वादयः ऋषयः एनं महापापं हुङ्कारेण मारितवन्तः। मृतशरीरम् अग्निसात् कृत्वा सुनीता राक्षसी माता तान्त्रिकरीत्या षण्मासादिकं तैलद्रोणादिषु निक्षिप्य यथावत् रक्षितवती। नृपतिविहीनो देशः चौरः दुष्टैश्च आक्रान्तः। जनानां पीडनम् असह्यमासीत्। तदानीं पुनः एते ऋषयः मृतशरीरं स्वीकृत्य ऊरुप्रदेशे विशिष्टरीत्या मतनं चक्रुः। तत्रस्थजीवकणेभ्यः झटिति कृष्णवर्णः विकृतः वामनः अलक्षणयुक्तः समुत्पन्नः अयं राजा भवितुं नार्हति इति मत्वा तस्य वने वासं विदधुः। निषादवंशस्थ मूलपुरुषः सञ्जातः सः इति उक्तमेव मया। अनुत्तमपराक्रमी स्फुरद्रूपी कश्चन भवेत् इति दृष्ट्या पुनः भुजयोः मध्ये मतनं विदधुः। तदानीं मिथुनं सञ्जातं पृथुराजः अर्चिदेवी इति। सर्वलक्षणः हरेः विशेष आवेशभरितः। अत्र स्त्रीपुरुषसंयोगं विना कथमुत्पन्नौ एतौ जनौ इत्येवं विचार्यमाणे इदमेव क्लोनिंग सिस्टम इति ज्ञातम्। आधुनिक विज्ञानि वरेभ्यः बहुतरं महाज्ञानिनस्ते ऋषिवर्याः न केवलं जीवत् शरीर उपरि किन्तु कुणपं स्वीकृत्य क्लोनिंग सिस्टम कृत्वा यशः सम्पादितं तैः। शरीरस्य कस्मिन् भागे कीदृश सामर्थ्यशालिनः जीवकणाः सन्ति तेषाम् अन्वेषण विधानं तच्छक्तिः सर्वं तेष्वेव आसीत्। कथं जीवकणेभ्यः झटिति सर्जनं विलम्बेन सृष्टिः इत्यादीन् बहून् विषयान् करतलामलकवत् ते ऋषयः ज्ञातवन्तः। पृथुचक्रवर्तिना तावत् अनन्तरं ये अनेन अस्माकं किं ज्ञायते भागवते स्पष्टतया एतद् उल्लिखितमस्ति। अतः क्लोनिंग सिस्टम तदानीमपि आसीत् इति। एवम् आधुनिकाः विचाराः अपि भागवते तत्र बहुधा उल्लिखितमस्ति, बहुधा वर्णितमस्ति भगवता व्यासेन। अतः तं व्यासं पुनः पुनः नमस्कृत्य अवकाशं दत्तवतां संस्थायाः अधिकारिणां तत्रापि मन्मित्राणां धनञ्जय महोदयानां अन्येषाञ्च हार्दं धन्यवादम् अहं कृतज्ञतापूर्वकं हार्दं धन्यवादं समर्पयामि। एतावदुक्त्वा विरमति अयं जनः, परन्तु अत्रस्थविषयाः नैव समाप्तिं गताः। वाग्व्यापारस्तु इदानीं समाप्तिं गच्छति। हरये नमः। श्रीकृष्णार्पणमस्तु। तत्र भवान् विपश्चितपश्चिमः प्रोफेसर सुरेशाचार्य महोदयः क्लुप्ते काले चतुर्थस्कन्धस्य समग्रमपि विषयं संगृह्य व्याख्यातवान्। अहं पूर्वमेव अवोचं यत् भागवतस्य कथाम् अज्ञातः पुरुषः प्रायः भारतभूमौ न भवत्येव इति। यतः अत्रत्याः पितामह सदृशाः पितामही सदृशाः जनाः बाल्यावस्थायामेव भागवतस्य कथाः, रामायणस्य कथाः, महाभारतस्य कथाः श्रावयन्त्येव। ये पुरुषाः, ये जनाः भारतभूमौ जनिं
लभमानाः अपि एताः कथाः गुरुकल्पेभ्यः तादृशेभ्यः जनेभ्यः न शृण्वन्ति तेषां जन्म एव व्यर्थम् इति मम आशयः। अतः सुरेशाचार्य महोदयः ताः कथाः विस्तृत्य न वदन्तः तत्र को वा विशेषांशः अस्ति इति विशेष्य अंशाः एव तेन स्वीकृताः निरूपिताश्च। तत्र विशिष्य व्यासरूपस्य भगवतः नारायणावतारत्व समर्थनम् एवं पुनः मूर्तिदेव्याम् अवतीर्णस्य नारायणस्य अवतारस्य को वा उद्देशः, दक्ष अध्वर प्रसंगस्य किं वा तात्पर्यम्, अन्ते च क्लोनिंग सिस्टम इति एतत् यत् आधुनिकानाम् आविष्करणमस्ति तत् अस्माकं ऋषिभिः पूर्वमेव कल्पितं, तत्सर्वं संक्षिप्य भागवते उक्तम् इत्यादयः नूतनाः अतिनूतनाः विषयाः प्रोफेसर सुरेशाचार्य महोदयेन निरूपिताः सन्ति। आदावेव गुरुचरणानां संस्मरणमपि तैः कृतम् इति अहं यदा वक्तुं गच्छामि अथवा वक्तुम् अग्रे सरामि बहवः विषयाः अत्र विशिष्य स्वीकर्तुं योग्याः सन्ति। कश्चन श्रोता प्रश्नमपि पृष्टवान् वेनः कीदृशः इति। तत्र वेनः प्रायः नास्तिकः एव, असुरः इत्यपि वयं कथयामः। यतः अष्टमस्कन्धे भागवते कदाचित् एवमस्ति, कथमोऽपि न वेन स्यात्, कोऽपि वेनसदृशः पुरुषः न भवेत्, यः सः अतीव नास्तिकः, परमात्मा नास्ति, न कोऽपि यज्ञयागादि कर्म कुर्यात् इति सः आदेशं दत्तवान्। तादृशः दुष्टः वेनः इति तस्य स्वरूपं भागवते इव उपवर्णितमस्ति। एतावता कालेन तत्र प्रोफेसर सुरेशाचार्य महोदयेन श्रीमद्भागवतस्य चतुर्थस्कन्धस्य कथा सम्यक् निरूपिता इति कारणेन तस्य विदुषः चरणनलिनयोः साष्टाङ्गं प्रणमामि। उभाभ्यामपि पक्षतः कृतज्ञताः भूरिशः भूरिशः अहं निवेदयामि। इदानीं पुनः अहम् अग्रे सरामि। अग्रे एकस्य श्रीमद्भागवत व्याख्यानस्य विमर्शः अस्ति। यादुपत्य व्याख्यानम् इति माध्वसम्प्रदाये अतीव प्रसिद्धं व्याख्यानमेतत्। अस्य विमर्शं करोति तत्र भवान् डॉक्टर विजयेन्द्राचार्य महोदयः। अयमपि विद्वान् बेंगलूरु नगरस्थे पूर्णप्रज्ञविद्यापीठे 12 वर्षाणि यावत् समवाप्तविद्यः। विशिष्य विद्यापीठ संस्थापकानां सदा हिंदू मतस्य प्रसारे कटिबद्धादराणां श्री विश्वेशतीर्थ श्रीमच्चरणानां प्रियः शिष्यः। योऽयं विद्वान् विश्वेशतीर्थ श्रीमच्चरणानां यानि व्याख्यानानि आसन् तेषां व्याख्यानानां समीक्षां कन्नड भाषायां संग्रहकर्ता अस्ति। इदानीं विश्वेशतीर्थ श्रीमच्चरणानां व्याख्यानं कथं वा आसीत् इति अग्रे ये जनाः पृच्छन्ति चेत् तत्र प्रमाणम् अयमेव भवति। डॉक्टर विजयेन्द्राचार्य महोदयः अयं विशिष्य तस्मिन् काले श्रीचरणैः साकं सर्वत्र देशे सञ्चारं कृत्वा तैः काले काले यद् व्याख्यातं तत् सर्वमपि एकत्र संगृहीतम् इति कारणेन श्रीमद्भागवतसारः, श्रीमद्रामायणसारः इत्यादयः नैके ग्रन्थाः अनेन महोदयेन
निर्मिताः सन्ति, विरचिताः सन्ति। विशिष्य अस्य महोदयस्य अयं परिश्रमः अस्ति यत् उडुपीस्थया तत्त्वसंशोधनसंसत् इति कयाचन संस्थया इदमिदानीमेव लक्षश्लोकात्मकं श्रीमन्महाभारतं प्रकाशितमस्ति। तस्य समग्रस्यापि प्रकाशने अयं मूलभूमिः अस्ति विजयेन्द्राचार्यः। इदानीं महाभारतस्य यः खिलभागः हरिवंशपुराणम् इति प्रसिद्धमस्ति, तस्य संस्करणे संशोधने च अयं प्रवृत्तः अस्ति। अचिरादेव अयमपि ग्रन्थः अनेन महोदयेन लोकार्पणं क्रियते इति अहं भावयामि। तत्तादृशं विपश्चिदपश्चिमम् अहं प्रार्थये। यादुपत्य व्याख्यानकरणेन विमर्शकरणेन अस्मान् सर्वान् श्रोतृवर्यान् तोषयतु भवान् इति अहं प्रार्थये। श्री गुरुभ्यो नमः। हरि ओम। सृष्टिस्थित्यप्ययेह नियतिदृशितमो बन्धमोक्षाश्च यस्मात् अस्य श्री ब्रह्मरुद्र प्रभृति सुरनरद्वीष शत्रुआत्मकस्य विष्णोर्व्यस्ताः समस्ताः सकलगुणनिधिः सर्वदोषव्यपेतः पूर्णानन्दो व्ययो यो गुरुरपि परमश्चिन्तयेतं महान्तम्। जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदायादिकवये मुह्यन्ति यं सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। ब्रह्मान्ता गुरवः साक्षात् इष्टं दैवं श्रियः पतिः आचार्याः श्रीमदाचार्याः सन्तु मे जन्म जन्मनि। शारदा भववाराशेः पारदा वरदा सतां नीरदा बहरेर्ज्ञान सारदा पातु सर्वदा। तपो विद्या विरक्त्यादि सद्गुणौघाकरानहं वादिराज गुरून् वन्दे हयग्रीवपदाश्रयान्। पूज्याय राघवेन्द्राय सत्यधर्मरताय च भजतां कल्पवृक्षाय नमतां कामधेनवे। औदार्यामलभक्तिलोककरुणा वैराग्य भाग्योज्ज्वलाः विद्यापीठमुखैर्महत्कृतिशतैः विस्मापयन्तो जगत्। छात्राः चित्रमशेषशास्त्रचतुराः स्वाध्यापनादेर्यतः साष्टाङ्गं प्रणमामि तान् गुरुवरान् विश्वेशतीर्थाह्वयान्। महत्कृतिशतैर्नित्यं विश्वरक्षणदीक्षितान् विश्वप्रसन्नचरणान् वन्दे विद्यागुरून् मम। स्वस्त्यस्तु सतां। श्री गुरुभ्यो नमः। वेद वेदांत अध्ययन संशोधन संस्थानं तथा संस्कृत भारती विद्वत् परिषत् इति उभय परिषदोः सहकारेण एषः कार्यक्रमः आयोजितः वर्तते। आयोजकं मम मित्रं धनञ्जय महोदयं विशेषतः अभिनन्द्य श्रोतृवृन्दस्य च अभिनन्दनं समर्पयित्वा यादुपत्यविषये यादवाचार्याः इति नामाङ्किताः यदुपत्याचार्याः इति तेषां प्रसिद्धिः वर्तते। भागवत व्याख्यानं कृतवन्तः। भागवत प्रकाशिका इति एतेषां कृतव्याख्यानस्य नाम। इतः पूर्वं तेषां विषये किञ्चित् चिन्तनं कृत्वा तदनन्तरं व्याख्यानविषये
वक्तुकामोऽस्मि। मध्वमते तावत् नैके विदुषः भागवत महापुराणस्य व्याख्यानं चक्रुः। आहत्य 16 जनानां व्याख्यानं वर्तते भागवतस्य। एतादृश व्याख्यानेषु अनन्यतमोऽयं व्याख्यानं यदुपत्याचार्येण कृतं भागवत प्रकाशिका व्याख्यानं। यदुपत्याचार्याः गृहस्थाश्रमिणः। कर्नाटकराज्ये उत्तरभारतेषु एतेषां वासः कल्पितः आसीत् इति ज्ञायते। एते आजन्मतः लक्ष्मीकटाक्षपात्रभूताः, तथापि शारदायाः कटाक्षं विना आत्मनः सौख्यं न भवति इति मत्वा स्वार्जितं सर्वस्वं धनं दानं कृत्वा विद्यार्जनाय काशीं प्रति गतवन्तः। तत्र तु काव्यशास्त्रं, व्याकरणशास्त्रम् एवमेव न्यायमीमांसाशास्त्रे च समधिगम्य चतुश्शास्त्रवैदुष्यम् अनितरसाधारणम् उपजगाम। तथापि तेषां मनसि एवं विचारः आसीत्, यावत् वेदान्तशास्त्रस्य अध्ययनं न भवति तावत् चतुश्शास्त्र अध्ययनस्य सार्थक्यं न भवति इति मत्वा मध्वशास्त्र अध्ययनाय कर्नाटकं प्रत्येव आगतवन्तः एते। तस्मिन् काले तु एतेषाम् अग्रजः एव वेदेशतीर्थ इति नाम्ना यतिर्भूत्वा प्रसिद्धिम् उपगतः। तैः साकं करणीयम् इति ते प्रतिज्ञां कृत्वा विशेषतः व्यासतीर्थ विरचिता तात्पर्यचन्द्रिका, तर्कताण्डवं तथा न्यायामृत ग्रन्थञ्च विशेषतः वेदेशतीर्थैः साकम् अध्ययनं कृतवन्तः। यादवार्याः टिप्पण्याचार्याः इत्येव विरुद्धभाजो अभवन्। तत्त्वसंख्यानग्रन्थस्य, यमकभारत इति ग्रन्थस्य, श्रीमन्न्यायसुधायाश्च अत्यपूर्वं व्याख्यानं विरचय्य सज्जनानां महदुपकारं कृतवन्तः। तथा भागवतस्यापि तथा भागवत तात्पर्यमिति श्रीमदानन्दतीर्थ भगवत्पादाचार्याणां व्याख्यानं वर्तते। तस्यापि विवरणं स्वव्याख्याने एते कृतवन्तः। भागवत श्लोकानां तथा भागवत तात्पर्यस्य च व्याख्यानं कृतमस्ति। अत्यपूर्वं व्याख्यानम्। एतेषां भागवत प्रवचनं श्रुत्वा नैके विदुषाः संसारादेव वैराग्यम् आप्नुयुरिति प्रथा प्रसिद्धिः वर्तते। एते तत्त्वप्रचाराय प्रयाणप्रसंगे सर्वदा इमं श्लोकं वदन्ति स्म इति श्रूयते। अग्रतो नारसिंहश्च पृष्ठतो गोपीनन्दनः उभयो पार्श्वयोरास्तां सशरौ रामलक्ष्मणौ इति। सर्वत्र दिक्षु स्थित्वा हरिरेव मां पालयति इति बुद्ध्या सञ्चरन्ति स्म। एकवारम् एवमेव गमनप्रसंगे चोराः चौर्याय एतेषां निकटे आगच्छन्। तदा सर्वत्र चोराणां नृसिंहरामकृष्णरूपैः भगवानेव स्थित्वा एतेषां रक्षणं कृतवान् इति दर्शनम् अभवत्। चोराः दृष्टवन्तः, शरणागताः अभवन्। एतेषां पादयोरुपरि पतितवन्तः। आश्चर्येण अपृच्छन् एते, किमर्थं चौर्यार्थम् आगतवन्तः भवन्तः मम पादे पतितवन्तः इति पृष्टवन्तः। ते चोराः उक्तवन्तः, भवतां सर्वत्र पूर्वभागे, पश्चिमभागे, दक्षिणभागे, उत्तरभागे च रामकृष्णरूपैः भगवान् एव स्थित्वा रक्षणं कुर्वन् अस्ति। तस्मात् अस्माकं एतादृश बुद्धिः न अभवत्।
विशेषतः भगवदनुग्रह पात्रभूताः भवन्तः अस्माकम् अपराधं क्षाम्यन्तु इति पादोपरि पतितवन्तः। एते उक्तवन्तः अहं सर्वदा श्लोकं पठामि, न तु भगवतः दर्शनं मम नैव अभवत्, यदा कदापि नैव अभवत्। इदानीं तु मम निकटे विद्यमान भगवद्रूपाणां दर्शनं भवताम् अभवत्। तस्मात् भवन्त एव पुण्यशालिनः, अहं तु पापी इति मत्वा भगवन्तम् एव स्मरणं कृत्वा स्वकीयं सर्वस्वं धनं चोरेभ्यः दत्त्वा सर्वस्वत्यागं कृत्वा वेदान्त अध्ययनाय गतवन्तः, भगवतस्य नाम संकीर्तनं कृतवन्तः इति वर्तते। एतादृश महिमा भागवतस्य। ये भागवतं पठन्ति, ये भागवतं शृण्वन्ति, तैः साकं भगवान् एव स्थित्वा रक्षणं करोति। षष्ठस्कन्धे उच्यते किल, हरिर्विदद्यात् मम सर्वरक्षां न्यस्ताङ्घ्रि पद्मः पतगेन्द्र पृष्ठे दरारि चर्मासि गदेषु चापपाशान् ददानोऽष्टगुणोऽष्टबाहुः। अष्टबाहुयुक्तः अष्टगुणयुक्तः भगवान् स्वकीय भक्तान् सर्वत्र स्थित्वा रक्षणं करोति। तस्मात् श्रीमद् आचार्यैरपि उच्यते रक्षतीत्येव विश्वासः। यस्य भक्तस्य भगवान् मम रक्षणं करोति इति विश्वासः वर्तते, नूनं भगवान् तं भक्तं रक्षत्येव इति निर्णयः वर्तते। शुकमुनिः यदा भागवतं सर्वेभ्यः परीक्षित प्रभृतीनाम् उपदेशं कृतवान्, तस्मिन् काले प्रह्लादः तालधारी तरलगतितयोद्धवः कांस्यधारी व्याख्याने उच्यते श्रीमच्चरणैः। प्रह्लादः तालधारी तरलगतितया उद्धवः कांस्यधारी वीणाधारी सुरर्षिः स्वरकुशलतया रामकर्तार्जुनोऽभूत् रागकर्ता अर्जुनोऽभूत् इंद्रो वादी जय जय सुकराः कीर्तने ते कुमाराः सनक सनंदनादयः कुमाराः यत्राग्रे भावभक्ता सरस रचनया व्यासपुत्रो बभूव इति। एतादृश भागवतस्य पुराणराट् इत्येव प्रसिद्धिम् उपगतस्य भागवतस्य व्याख्यानावसरे यादवार्यैः एवं प्रतिज्ञा क्रियते, न पाण्डित्यात् न मात्सर्यात् न च अर्थादिव्यपेक्षया यत्नोऽयं किन्तु वा। अहं भागवतस्य व्याख्यानं करोमि। व्याख्यानस्य उद्देशः न किमपि मम पाण्डित्य प्रदर्शनाय नैव व्याख्यानं कृतवान्, अथवा इतरैः सम्यक् व्याख्यानं न कृतम् इति मात्सर्यबुद्ध्या नैव व्याख्यातम्। अर्थादिव्यपेक्षया भागवत लेखनं कृतं चेत् यः कोऽपि संघसंस्थायाः सकाशात् अधिकधनम् आगच्छति इति बुद्ध्या नैव व्याख्यानं कृतवान्, किन्तु वाक् बुद्धिशुद्ध्यर्थं मम बुद्धिशुद्धये वाक् शुद्धये च व्याख्यानं कृतवान् अहम् इति शुद्धबुद्ध्या ये भगवद्भक्ताः सन्ति तेषाम् उपकारायैव भागवतव्याख्यानं कृतवन्तः एते महानुभावाः। भावप्रकाशिका व्याख्यानस्य प्रकारः कथं वर्तते, व्याख्यान प्रकाशः कथं देदीप्यते, व्याख्यानस्य सौरभ्यं वा कथं वर्तते इति यत्किञ्चित् आघ्राणनं कुर्मः। आगच्छन्तु। प्रथमतः प्रथमस्कन्धे प्रथमाध्याये एकः श्लोकः वर्तते। व्यासमुनेः सकाशात् नारदस्य
स्वात्मचरित कथन प्रसंगे कथितोऽयं श्लोकः। नैष्कर्ममप्यच्युत भाववर्जितं न शोभते ज्ञानमलं निरञ्जनं कुतः पुनः शश्वतभद्रमीश्वरे न चार्पितं कर्म यदप्यकारणम्। श्लोकाभिप्रायस्तु एवं वर्तते। इदानीम् एकः साधकः निष्कामकर्म करोति, ज्ञानमपि तस्य वर्तते, तथापि तस्य हृदये हरिभक्तिर्नास्ति। पुनः एकः वर्तते, ज्ञानपूर्वकम् एकः सम्यक् अध्ययनं करोति, तस्य हरिभक्तिर्नास्ति। अन्यः एकः वर्तते, सम्यक् कर्म करोति, नित्यनैमित्यादिकं कर्म सम्यगेव अनुष्ठानं करोति। प्रतिदिनं 4 प्रातःकालः सः उत्थाय सन्ध्यावन्दनादिकं करोति, 1000 गायत्री जपं करोति। अस्मिन् दिने 10 गायत्री जपपराः एव नास्ति, एषः 1000 गायत्रीं भजते। तथा एवमेव सत्कर्म कुर्वन्नेव अस्ति, तथापि हृदये भक्तिर्नास्ति। तस्य किं फलं भवति इत्यस्य नारदमुनिना प्रणीतम्। नैष्कर्ममपि अच्युत भाववर्जितं न शोभते ज्ञानमलं निरञ्जनम्। अलम निरञ्जनम् एते व्याख्यानं कुर्वन्ति, शृण्वन्तु। अलम निरञ्जनं सम्पादने काले दोषनाशादकं ज्ञानं हरिविषयकं परोक्षज्ञानं नैष्कर्म्यमपि निष्कर्मणो मोक्षस्य जनने योग्यमपि अच्युते भावो भक्तिः तेन वर्जितं चेत् न शोभते न मोक्षजनकं भवति। शास्त्रे एवं वर्तते, यः निष्काम कर्म करोति अथवा ज्ञानं सम्यक् सम्पादयति तस्य मोक्षः भवति इति सिद्धान्तः वर्तते। तथापि तत्र एकः अंशः योजनीयः भवति। ज्ञानपूर्वः परस्नेहः स्नेहो भक्तिरुदारतः। ज्ञानपूर्वक स्नेहः आवश्यकः। भगवती ज्ञानं यथा आवश्यकं तथा भक्तिरपि आवश्यकी। तस्मात् अच्युते भावो भक्तिः वर्जितं चेत् न शोभते इत्यस्य न मोक्षजनकं भवति। तदा शश्वत अभद्रं साधनकाले दोष अविनाभूतं। नाम सः साधनानुष्ठान समये न किमपि अपराधं नैव कृतवान्, तथापि तस्य मोक्षः न भवति। कुतः? भक्तेः अभावात्। सर्वारम्भा हि दोषेण धूमेन अग्निरिवावृताः इति कृष्णेनापि उक्तम्। ईश्वरे नैव अर्पितं भक्तिपूर्वकं भगवदर्पणं विनैव कृतं न शोभते। कुतः? यदा भक्त्यभावे न मोक्षजनकं तदा तदवरं कर्म भक्त्यभावे मोक्षजनकं न भवति इति किं वाच्यमिति भावः। श्लोकस्य गूढाभिप्रायम् एते एवं प्रकटीकुर्वन्ति। कर्मणा त्वदमप्रोक्तः इति वाक्यं वर्तते। कर्म कृत्वा यादृशं सिद्धिम् आप्नोति तस्मादपि ज्ञानं लब्ध्वा सिद्धिः अतीव आधिक्येन भवति। यः ज्ञानी सः भक्तिं नैव प्राप्तवान् तस्य मोक्षः नैव भवति। फलम् अनपेक्ष्य ज्ञानं लब्ध्वा विशेषतः साधनाशीलस्य पुरुषस्य मोक्षः नैव भवति इति सिद्धान्तः वर्तते। एवं चेत् सत्कर्मानुष्ठानशीलस्य भक्तिहीनस्य केशवे भक्तिहीनस्य कथं मोक्षः भवति?
नैष्कर्ममपि अच्युत भाववर्जितं निरञ्जनम् अलम ज्ञानम् अलम न शोभते उत पुनः शश्वत अभद्रमीश्वरे न चार्पितं कर्म यदप्यकारणम्। एतदेव श्रीमदाचार्यैः उक्तं यस्य देवे पराभक्तिः यथा देवे तथा गुरौ तस्यैव कथिताख्यर्थाः प्रकाशन्ते महात्मनः। गुरौ भक्तिः तथा भगवती भक्तिः अतिशयेन कार्या। शंकर भगवत्पादैरपि उक्तं मोक्ष साधन सामग्र्यां भक्तिरेव गरीयसी इति। तस्मात् सर्वैरपि अवश्यं भक्तिः करणीया भवति। यमैवै शृणुते तेन लभ्यः तस्यैष आत्मा विरुणते तनुं स्वाम् इत्यादि प्रमाणम् अत्र उदाहरन्ति। यद्वासुदेव शरणाः विदुरञ्जसैव शरणागतिः अत्यावश्यकम् तथा एव भक्तिरपि अत्यन्तम् आवश्यकम्। येषां हृदये हरिभक्तिर्नास्ति तेषां मोक्षः नास्ति इति भागवते सिद्धान्तितम्। तस्मात् भागवत पुराणम् इत्युक्ते भक्तिप्राधान्येन एतत् श्रवणं करणीयं तथा प्रवचनमपि करणीयं। नो चेत् नाम भागवत पुराणं सर्वं सञ्जातं तथापि हृदये भक्तिः नैव उदेति इत्युक्ते तत् प्रवचनादिकं व्यर्थमेव भवति इति भागवत प्रारम्भे महर्षिभिः उक्तं वर्तते। तथैव अग्रे एकः श्लोकः वर्तते। त्यक्त्वा स्वधर्मं चरणाम्बुजं हरेः भजन्न पक्वोऽथ पतेत्ततो यदि यत्र क्व वा भद्रमभूष्याम् अभूदमुष्या गोवार्थम् आप्तो भजतां स्वधर्मम्। आपाततः भासमानः अर्थः एव एकः वर्तते, अन्तर्गतः अर्थः एव अन्यः वर्तते। आपाततः भासमानः अर्थस्तु सर्वे स्वधर्मं त्यक्त्वा चरणाम्बुजं भजेत्। भगवतः चरणाम्बुजं यः स्वधर्मं त्यक्त्वा भजेत् तस्य श्रेयो भवति इति आपाततः भासमानः अर्थः। तथा नैव व्याख्यानं करणीयम्। एते व्याख्यानं कुर्वन्ति ननु हरिभक्ति जननाय हरिमाहात्म्य प्रतिपादके ग्रन्थे मया कृते सति तदभ्यासिनां हरावेव स्निग्धानां नित्यनैमित्तिकादि धर्मसङ्कोचः प्राप्नोति। इदानीं भागवत ग्रन्थे 18,000 श्लोकाः सन्ति। एतादृश भागवत अध्ययने प्रवृत्तः यः तस्य अतीव अध्ययन आसक्तो सति तत्रैव मनोरतिः भवति, मनसः रतिः भवति। तदा किं भवति? अध्ययने मग्नस्य पुरुषस्य कालज्ञानं नैव भवति। इदानीं सन्ध्याकालः समागतः, मया सन्ध्यावन्दनं करणीयम्, एतादृशमतिः नैव आगच्छति। यतोहि सः भागवते रक्तः। तस्मात् भवद्भिः एतादृश भागवत व्याख्यानं भागवत ग्रन्थरचनं कृतं, महर्षिणा कृतम्। अध्ययन प्रवृत्तो सति नित्यनैमित्तिक कर्मानुष्ठानस्य प्रतिबन्धकः भवति। एतादृश ग्रन्थ अध्ययन प्रवृत्तिः करणीयो वा न वा? कृतं चेत् नित्यनैमित्तिक कार्यस्य विघ्नं भवति, न कृतं चेत् भक्तिः नैव उदेति, मोक्षः न भवति। किं करणीयम् इति पूर्वः पक्षः। तस्मात् अत्र उत्तरं दीयते नारद महर्षिणा त्यक्त्वा स्वधर्मम् इति। स्वधर्मं त्यक्त्वा नाम साकल्येन धर्मं त्यक्त्वा इति अस्य न अर्थः। स्वधर्मसङ्कोचः प्राप्तः अपि अकिञ्चित्करः। इदानीम् एकः भागवतप्रवचनं करोति, तस्मिन् प्रसंगे भागवत प्रवचनमेव साधकेन श्रवणं करणीयम्। इदानीं मम
सन्ध्यावन्दनादिकर्म कर्तुं समयः वर्तते, तस्मात् अहम् इदानीं सन्ध्यावन्दनमेव करोमि इति उक्तं चेत् तादृशज्ञानलोपः भवति। तस्मात् तदा किं करणीयं? 10 वारं गायत्रीं जप्त्वा शीघ्रं भागवतप्रवचनाय आगन्तव्यम्। नो चेत् भागवतप्रवचनसमाप्त्यनन्तरं किञ्चित् जपः करणीयः। नाम सहस्रसङ्ख्यया गायत्री जपेन यत् फलं प्राप्नोति तत् भागवतश्रवणानन्तरं कृत 10 गायत्र्यैव लभ्यते इति भागवत अभिप्रायः। स्वधर्मं नाम सहज धर्मसङ्कोचः प्राप्तः अपि अकिञ्चित्करः इति एतेषां व्याख्यानं। संकुच्य इत्यर्थः। अपक्वो भक्ति परिपाकशून्यः ततो भजनात् यदि पतेत्। इदानीम् अन्यः एकः विषयः वर्तते अस्मिन् श्लोके। चरणाम्बुजं हरेः भजन् अपक्वः। इदानीं भागवतश्रवणं कुर्वन् अस्ति एकः साधकः। श्रवणप्रसङ्गेव मध्यकाले तस्य कोरोन अटैक अभवत्, प्राणमेव गतम्। म्यूट अस्ति। सः अपक्वः भूत्वा मृतः। इदानीं सम्यक् साधनानुष्ठानं नैव कृतं, भागवतश्रवणं कृत्वा मृतवान्। तस्मिन् प्रसङ्गे तस्य किं भवति इति पुनः प्रश्नः वर्तते। अपक्वः भक्ति परिपाकशून्यः ततः भजनात् यदि पतेत्, अंतराय विहतः सन् स्खलेत्, म्रियते वा तदपि उच्यते। पतेत् वा म्रियते वा स्खलितो वा तर्हि यत्र क्व वा जन्मनि अमुष्य भक्तिरासक्तस्य भद्रमभूत् भद्रमेव भविष्यति। आहत्य एवम् अभिप्रायः अत्र स्वीकृतः। इदानीं भागवतश्रवणं भक्त्या यः शृण्वन् मृतः तस्य जन्मान्तरे शीघ्रं योग्यजन्म लभ्यते। तदेव कृष्णेनापि उक्तं किल, क्षिप्रं भवति धर्मात्मा शश्वच्छान्तिं निगच्छति, कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति। मन्मना भव मद्भक्तो भव मद्याजी मां नमस्कुरु मामे वैश्यसि कौन्तेय प्रतिजाने प्रियोसि मे। एतादृश प्रमाण अनेक प्रमाणानि अत्र उदाहरणं कुर्वन्ति। तस्मात् स्वधर्म संकोच निमित्तः अनर्थः भागवतश्रवणेन नैव भवति। तस्मात् धर्म नित्यकर्म संकोचः क्रियताम्, न तु भागवतश्रवण संकोचः। येन केनापि पुरुषेण भागवतश्रवणं करणीयमेव। महत्फलं वर्तते भागवतश्रवणाय इति एतादृश व्याख्यानं कृतवन्तः। यत्र क्वा भद्रम् अभूत् अमुष्य को वा अर्थम् आप्तो भजतां स्वधर्मम्। अभजतामिति पदच्छेदः अपि भवति, भजतामिति पदच्छेदः अपि भवति। अभजतां भक्तिम् अकुर्वतां स्वधर्मं भजतामपि पतनमेव भवति। भक्तिं कुर्वतां स्वधर्म संकोचः येन क्रियते तस्यापि उद्धारः एव भवति, मोक्ष एव भवति। तस्मात् कर्मलाभादपि ज्ञानस्य लाभः वरं, तथा च हरिभक्तिं संकुच्य स्वधर्ममेव सम्यक् भजतां कुर्वताम् अनर्थः भवति। धर्मं संकुच्य हरिभक्तिं कुर्वतां पुरुषार्थः भवति। तस्मात् सर्वैरपि भक्तिः करणीया भवति। एतादृश अत्यन्तं सुन्दरं व्याख्यानं कृतमत्र। त्यक्त्वा स्वधर्मं चरणाम्भुजं हरेः भजन् अपक्वोऽथ पतेत् ततो यदि
यत्र क्व वा भद्रमभूदमुष्य को वा अर्थ आप्तो भजतां स्वधर्मम्। तस्मात् एतादृश अनेक मनसि विद्यमान संशयानामपि उत्तरतया व्याख्यानं प्रवृत्तम्। एवमेव चिन्तनं करणीयम्। अत्यन्तं स्वरसं व्याख्यानं विस्तारः वर्तते। इदं भागवतं नाम नृजन्मनि न तुष्येत किं फलं यमनश्वरे। द्वितीय स्कंदे सप्तमोऽध्याये एकः प्रसंगः वर्तते। नारदं प्रति चतुर्मुख ब्रह्मणः वचनम्। नृजन्मनि न तुष्येत किं फलं यमनश्वरे कृष्णे यद्यपवर्गेशे भक्ति स्यान्नानपायिनी। नृजन्मनि न तुष्येत, नृजन्म लब्धं मया नृजन्म लब्धं तस्मात् सम्यक् अस्मिन् काले सर्वैरपि उच्यते किल एन्जाय् करणीयं मनुष्यजन्मनि एन्जाय् इति, तत् नैव करणीयम्। नृजन्मनि न तुष्येत किं फलं यमनश्वरे। व्याख्यानं क्रियते किं फलं यमनश्वरे, यमेन नाशं गच्छति। तस्मात् नृजन्मनि न तुष्येत कृष्णे यदि अपवर्गेशे भक्ति स्यान्नानपायिनी। अनपायिनी इत्युक्तौ नित्या इति। न नित्या भक्तिः अपवर्गेशे कृष्णे न कृता चेत्, नित्या भक्तिः अपवर्गेशे कृष्णे न कृता चेत् नृजन्मनि सन्तोषः न विद्यते। यतः यमनश्वरे यमेन नाशं गच्छति। विद्युच्चलं जीवितम् इति आभाणकं वर्तते। विद्युत् संचारः झटिति भवति, झटिति नश्यति। तथैव अस्माकं जीवनं। यस्मिन् यावत्कालपर्यन्तं भगवतः अनुग्रहं वर्तते तावत्कालपर्यन्तमेव जीवनं। तस्मात् क्षणं मित्तं क्षणं वयः इत्येव आभाणकं वर्तते किल। तत् मनसि धृत्वा सर्वदा भगवच्चिन्तनं करणीयम्। तत्र तु अतीव स्वारस्यं वर्तते। अस्य श्लोकाभिप्रायस्तु यथा एकः IAS अध्ययनं कृतवान्। IAS अतीव श्रेष्ठ अध्ययनं, लौकिकाध्ययनं कृतवान्। अध्ययनानन्तरं विशेषतः गवर्नमेंट द्वारा अड्वर्टैज आगमत् एकम्, ये वीथ्यां परिमार्जयन्ति तेषां सहस्ररूप्यकाणि प्रतिमासं दीयते इति अड्वर्टैज। IAS कृतवान्, जाहीरात् इति उच्यते किल, अड्वर्टैज। तत्र दृष्टवान् वीथ्यां परिमार्जनं कृतं चेत् मासिकवेतनं सहस्ररूप्यकाणि इति। IAS अध्ययनं कृत्वा वीथ्यां परिमार्जनं कृतं चेत् मासिकवेतनं सहस्ररूप्यकाणि इत्युक्ते यः कोऽपि अङ्गीकरोति वा? गवर्नमेंट द्वारा परिमार्जनकर्मणि नियुक्तोऽहमिति मोदं प्राप्नोति वा? मम तु बहु अध्ययनं कृतम्, अत्यन्त निकृष्टं कर्म एतत्, नैव करोमि इत्येव मनसि भासते। एतादृश अभिप्रायेण अत्र अयं श्लोकः वर्तते। नृजन्मनि सम्पादनीयं फलम् अन्यदेव, न तु विषयभोगादिकं। भक्तिरेव सम्पाद्यं नृजन्मनि, विषयभोगादिकं सर्वत्रापि वर्तते। भागवते एव अन्यः श्लोकः वर्तते। सर्वेषामपि जन्तूनां सततं देहपोषणे अस्ति प्रज्ञा निजायत्त को विशेषः तया नृणाम्। सर्वेषामपि जन्तूनां देहपोषणे प्रज्ञा अस्ति।
मम सुताः, मम भार्या, मम गृहम् इत्यादि भावना सर्वेषामपि जन्तूनाम् अस्त्येव। तस्मात् अन्यत् वाक्यं वर्तते किल, साक्षात् पशुः पुच्छविषाणहीनः, ये नृजन्मनि भगवद्ज्ञानं न सम्पादयन्ति ते खरोष्ट्रतुल्याः इति निन्दनं कुर्वन्ति। अत्र अपवर्ग ईशे इति वर्तते कृष्णस्य विशेषणम्। अपवर्ग ईशे, अपवर्ग इत्युक्ते यत्र वैकुण्ठे पवर्गस्य अवकाशः नास्ति, न विद्यते पवर्गः यत्र तत् अपवर्गः। अपवर्गस्य ईशः अपवर्गेशः। पवर्ग इत्युक्ते प प ब भ म इति अत्र पञ्च अक्षराणि सन्ति। प इत्युक्ते पतनं, फ इत्युक्ते फलं, ब इत्युक्ते बन्धः, भ इत्युक्ते भयं, म इत्युक्ते ममता। यत्र वैकुण्ठलोके पतनं फलं, बन्धः भयं, भयः भयं तथा ममता, पवर्गः एव नास्ति, तत् वैकुण्ठस्थानं। तस्य ईशः भगवान् कृष्णः। तस्मिन् भक्तिः कृता चेत् तादृशस्थानं सः दास्यति इति व्याख्यानं कृतवन्तः। विषय भोगादिरूपफलस्य सत्त्वात् इत्यतः आक्षेपोक्तेः अभिप्रायं प्रमाणेनैव दर्शयति। अत्र नृजन्मनि न तुष्येत किं फलं यमनश्वरे। किं फलम् इत्युक्ते फलमेव नास्ति इत्यर्थः। अत्र श्रीमदाचार्यैः किञ्चित् उच्यते, आक्षिप्यते किमित्येतत् यतो अल्पफलता भवेत्। अल्पफलविषये किं फलम् इत्युच्यते, फलं नास्ति इत्येव अभिप्रायः। वस्तुनो यस्य च अल्पत्वं पुंसो वा नेति चोच्यते। नृजन्मनि न तुष्येत नङ् पदस्य अथवा किमिति पदस्य च किमपि फलं नास्त्येव इति अत्र अभिप्रायः। यस्य च वस्तुनः अल्पत्वं तदपि किम् इति आक्षिप्यते। यस्य वा पुंसः अल्पत्वं सोऽपि किम् इत्य आक्षिप्यते। तस्मात् किमपि किञ्चिदपि फल अभावात् विषयसुखादिकम् अकिञ्चित्करम्। तस्मादेव उक्तम्, IAS अध्ययनं कृत्वा वीथ्यां परिमार्जनं कृतं चेत्, सहस्ररूप्यकाणि स्वीकृत्य परिमार्जनं कृतं चेत् यथा भवति, तथा नृजन्म लब्ध्वा विषयपदार्थ स्वीकारादिकं कृतं चेत् अनर्थः भवति। तस्मात् अहो नृजन्म अखिल धर्म शोभनम कृपया सर्वे म्यूट भवन्तु। पुनः पुनः विघ्नः भवति। भवतामेव म्यूट कर्तुं शक्यते धनञ्जयाचार्याः। सर्वेषां कृते म्यूट कर्तुं भवतामेव शक्यते। भवतु कुर्मः। अहं कुर्वन् अस्मि, परन्तु सर्वेषां भवति, भवतामपि भवति। अहं पुनः भवद्भिरेव तदपि कर्तुं शक्यते, उद्घाटनं कर्तुं शक्यते। भवतु नाम अग्रे चालयन्तु। तथैव तृतीयस्कन्द प्रसंगे सृष्ट्यादिकथन प्रसंगे एवं वर्तते। अर्वाक् स्रोतस्तु नवमः क्षत्तरेकविधो नृणाम् रजोदिकाः कर्मपराः दुःखे च सुखमानिनः। अर्वाक् स्रोतस्तु नवमः। अर्वाक् स्रोतसां सम्बन्धित्वात् अर्वाक् स्रोतो नामकः। अत्र स्रोत इति छान्दसम्। अत्र तु एवं व्याख्यानं कुर्वन्ति, रजोदिकाः कर्मपराः दुःखे च सुखमानिनः। अर्वाक् स्रोतः, अर्वाक् स्रोतलक्षणयुक्तः मनुष्यः। ते मनुष्याः अधिक रजोगुणयुक्ताः, कर्मेषु आसक्ताः,
दुःखं कर्म कृत्वा सुखमिति मन्यन्ते। अत्र तु विस्तृतया व्याख्यानं वर्तते। रजोनिष्ठाः तमोनिष्ठाः द्वेधा अर्वाक् स्रोतसः स्मृताः असुराद्याः तमोनिष्ठाः मानुषास्तु रजोदिकाः इति व्योमसंहिता वचनम् अत्र श्रीमदाचार्यैः उदाहृतं वर्तते। रजोनिष्ठाः तमोनिष्ठाः अस्मिन् श्लोके केवल मनुष्य स्वभावः नैव वर्णितः, अपि तु असुराणां स्वभावोऽपि वर्णितः। यतोहि जलं पीत्वा जलमित्येव मन्यन्ते मनुष्याः, तथा नैव मन्यन्ते असुराः। अत्र तु श्लोके उक्तं दुःखे च सुखमानिनः अन्यथा ज्ञानिनां लक्षणम् अस्मिन् श्लोके उक्तं। तत् व्याख्यानं कुर्वन्ति अन्यथा ज्ञानस्वभावः असुराणां स्वभावः। गीतायां कृष्णेनापि उक्तं किल अन्यथा एव जानन्ति असुराः, ते दुःखरूपे अन्यथा एव परतत्त्वम् अन्यथा एव जानन्ति। तस्मात् अन्यथा ज्ञानलक्षणं मनुष्याणां नैव वर्तते, एतच्च असुराणां लक्षणं। तस्मात् अस्मिन् श्लोके अभिप्रायद्वयं वर्तते, रजोनिष्ठाः तमोनिष्ठाः इति। असुराद्याः तमोनिष्ठाः ते दुःखीभूतकर्म कृत्वा तत् सुखमिति मन्यन्ते। दुःखे च सुखमानिनः असुराः सर्वार्थान् विपरीतांश्च बुद्धिः सा पार्थतामसी इति कृष्णेन उक्तम्। सर्वार्थान् विपरीतान् परतत्त्वविषये अन्यथा जानन्ति, अपरतत्त्वविषये जगद्विषये अपि अन्यथा जानन्ति। तत् असुरस्वभावः वर्तते। तस्मात् नृणामिति मनुष्यप्रसङ्गः अत्र दृश्यते। तथापि उत्तरत्र दुःखे च सुखमानिनः इति आसुरीलक्षणं वर्तते। तस्मात् उभयमपि अत्र स्वीकार्यं। रजोनिष्ठाः तमोनिष्ठाः द्वेधा अर्वाक् स्रोतसः स्मृताः इति बहु सुन्दरतया अस्य श्लोकस्य व्याख्यानं कृतमस्ति। एवमेव समयः भवति इति मत्वा अग्रे गच्छामि। प्रथमस्कन्धे द्वितीयस्कन्धे तथा तृतीयस्कन्धे एकः श्लोकः कथितः मया। चतुर्थस्कन्धेपि एकः श्लोकः वर्तते। यद्ब्रह्म नित्यं विरजं सनातनं श्रद्धा तपो मंगलमौन संयमैः समाधिना बिभ्रतिहार्थसिद्धये यत्रेदमादर्श इवावभासते। हरिज्ञानपराः अपरोक्षज्ञानवन्तश्च सर्वे अपि परमहंसाः। अत्र ब्रह्मज्ञानं सम्पादनीयम्। ब्रह्मणः लक्षणं तु विरजं सनातनं नित्यम् इत्यादि विशेषणैः उच्यते। श्रद्धा तपो मंगल मौन संयमैः। भगवान् सर्वेषां प्राणिनां हृदये तिष्ठति। कृष्ण एव उक्तवान्, ईश्वरः सर्वभूतानां सर्वभूतान्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत इति। सर्वेषां प्राणिनां हृदये भगवान् स्थितः। एतादृश प्रसंगे सर्वैरपि हृद्गुहाशये भगवान् वर्तते। सर्वेषामपि हृदये भगवान् वर्तते। सर्वैरपि भगवान् प्राप्तवान्। एवं व्याख्यानं कर्तुं शक्यते वा? नैव। यैः श्रद्धातपो मंगलमौन संयमैः समाधिना बिभ्रत्। सर्वेषामपि सर्वे अपि प्राणिनः हृदये धृतवन्तः, ज्ञानेन नैव धृतवन्तः। एवमेव भगवान् वर्तते, एते वर्तन्ते। तादृश भावनया मोक्षः नैव भवति।
ब्रह्म धर्तव्यं श्रद्धा तपो मंगल मौन संयमैः धर्तव्यं भवति। अत्र मंगलं नाम विहिताचरणं विहित कर्माचरणं करणीयं, निषिद्ध वर्जनं च करणीयं, प्रशस्ताचरणं नित्यम् अप्रशस्त विवर्जनम् एतद्धि मंगलं प्रोक्तं मुनिभिः तत्त्वदर्शिभिः इति वचनात् मौनं नाम व्यर्थ वचन क्रिया संत्यागः, संयमः इत्यस्य इंद्रिय नियमनम्। एवं प्रतिपदस्यापि अपूर्वतया व्याख्यानम् अत्र कृतमस्ति। एवमेव पञ्चमस्कन्धे अपि व्याख्यानं कृतमस्ति। भारतवर्षम् अधिकृत्य वर्णितवन्तः भागवते भगवद्विषयेऽपि वर्णनं कृतमस्ति। भारतवर्षमधिकृत्य एकः श्लोकः वर्तते। कल्पायुषां स्थानजयात् पुनर्भवात् क्षणायुषां भारतभूजयो वरः क्षणेन मर्त्येन कृतं मनस्विनः सन्न्यस्य संयात्य भयं पदं हरेः। अस्य श्लोकाभिप्रायः एवं व्याख्यातं वर्तते। कल्पायुषां स्थानजयात्, कल्पायुषां स्थानजयात्, अत्र कल्पः ब्रह्मदिनं, तावत्पर्यन्तम् आयुः येषां तेषां स्थानं महर्लोकः, महर्लोके तु काल्पिका इत्युक्तत्वात् तस्य जयः प्राप्तिः। क्षणायुषाम् अल्पायुषां मर्त्यानां भारत भूजयो भारतवर्ष प्राप्तिः। एते वदन्ति महर्लोक जयस्यापि अवरत्वं वर्तते। भारत भूजयत्वं तत्र अवरत्वं नास्ति। यतः एकः पुरुषः महर्लोके विद्यमानः अपि तस्य पुनः अधःपतनं वर्तते। अस्मिन् भारतदेशे यः सम्यक् भगवद्भक्तिं करोति, साधनानुष्ठानं करोति, तस्य अपवर्गः एव भवति। पतनरहितः लोकः समधिगम्यते। तस्मात् कल्पायुषां स्थानजयात् पुनर्भवात् क्षणायुषां भारतभुजयो वरः। अपनरावृत्तिरूप मोक्षहेतुत्वात् भारतभुजयो वरः। यतः क्षणेन मर्त्येन कृतं मनस्विनः सन्न्यस्य संयात्य भयं पदं हरेः। अनेन महर्लोकवासिनां कल्पपर्यन्तम् आयुः न श्रेष्ठम्। महर्लोकवासिनां कल्पपर्यन्तम् आयुः न श्रेष्ठम्। मरणशीलेन मर्त्येन देहेन कृतं कर्मादिकं मनस्विनः जितमनस्काः पुरुषाः सन्न्यस्य हरौ समर्प्य हरेः अभयं पदं संयान्ति। ये भारतवर्षे भक्तिं कृत्वा मृताः तेषां भगवान् अभयदो भवति। तथा महर्लोके विद्यमानः पुरुषः हरिभक्तिविहीनश्चेत् अधःपतनमेव अनुभवति। तस्मात् भारतभूजयो वरः। भारतदेशवासं कुर्वन्तु, अन्यदेशगमनं मास्तु इति विशेषतया अत्र नृजन्म प्राप्तौ भारत भावना, भारतदेशस्य भावना, भारतीय भावना अत्यन्तम् आवश्यकम् इति अत्यन्तं सरसम् अत्र व्याख्यातं वर्तते। षष्ठस्कन्धस्य व्याख्यानस्य उपलब्धिः नास्ति, वर्तते व्याख्यानं वर्तते। स्कन्धपर्यन्तं व्याख्यानं कृतवन्तः। तदनन्तरं सत्यधर्मतीर्थानां व्याख्या वर्तते। सप्तमस्कन्धे तावत् अन्तिमोऽयं तेषां व्याख्यान प्रसङ्गः एवं वर्तते। विशेषतः सुखमैन्द्रियकं दैत्याः देहयोगेन देहिनां सर्वत्र लभ्यते दैवात् यथा दुःखमयत्नतः। प्रह्लाद वचनं।
दैत्यानां कृते प्रह्लादः उपदेशं करोति। दैत्याः सुखमैन्द्रियकं दैत्याः देहयोगेन देहिनां सर्वत्र लभ्यते दैवात् यथा दुःखमयत्नतः। नाम ऐन्द्रियकं नाम इंद्रिय विषय संबंधी सुखं सर्वयोनिषु वर्तते। देहयोगेन नानादेह संबंधेन सर्वत्र पश्वादिजन्मस्वपि दैवात् अदृष्टप्रेरक ईश्वरात् सर्वत्र लभ्यते। अयत्नतः यथा दुःखं प्राप्नोति तथा सुखमपि प्राप्नोत्येव। तस्मात् सुखविषये प्रयासः न करणीयः। तत्प्रयासो न कर्तव्यो यत आयुर्वेयः परं न तथा विन्दते क्षेमं मुकुन्द चरणाम्बुजम्। पूर्वमेव उक्तं किल, सर्वास्वपि योनिषु दुःखस्य आधिक्यं वर्तते, सुखमपि वर्तते। अत्र स्वारसिकः सन्देशः एवं वर्तते, अयत्नतः दुःखं प्राप्नोति। इदानीं यः कोऽपि इच्छति वा वाञ्छति वा मम कोविड् भवतु, अहं चिकित्सालयं प्रति गच्छामि इति यः कोऽपि मनसि संकल्पं करोति वा, अनिच्छयापि रोगादिकं यथा प्राप्नोति तथा सुखादिकमपि प्राप्नोत्येव। तस्मिन् विषये भवतां प्रयत्नः मा भूत्। तत्प्रयासो न कर्तव्यः यथा आयुर्वेयः परम्। सुखस्य दुःखस्य न कोऽपि दाता परो ददातीति कुबुद्धिरेषा। कर्ममनुसृत्य सुखमपि भवति दुःखमपि भवति, चक्रवत् परिवर्तन्ते। सुखं ईशेच्छया नृणां दुःखं चापि तदिच्छया न स्वेच्छया भवेत् किंचित्। स्वेच्छया सुखमपि न भवति दुःखमपि न भवति। सर्वेषामपि जन्तूनां मनसि किं वर्तते, सुखमेव मे स्यात् दुःखं मनागपि मा भूत् इति वर्तते। तथापि दुःखम् आगमिष्यति, दुःखम् अनुभवामः। यथा असंकल्पित दुःखः जीवने आगमिष्यति तथा असंकल्पितोपि सुखम् आगमिष्यत्येव। सुख दुःख विषये प्रयत्नः न करणीयः। जीवने यदि प्रयत्नः क्रियते भगवत्पादारविन्द भजने एव प्रयत्नः करणीयः इति सम्यक् सिद्धान्तं कृत्वा ते व्याख्यान समाप्तिं कृतवन्तः। एतादृश सरस व्याख्यान प्रसंगः मम दैवात् लब्धः। सर्वदा अहं कर्णाटक भाषायां प्रवचनं करोमि। संस्कृत भाषायां अत्र श्रोतारः श्रोतॄणां संख्या अतीव विरलः वर्तते। तस्मात् वक्तुम् अवसरः नास्ति, प्रसंगः नास्ति। अत्र वाग्दोषाः यदि स्युः मम यदि गुणाः स्युः मम गुरूणां कृपया इति उक्त्वा एतादृश प्रसंगं यः अदात् मम मित्रं धनञ्जय महोदयः, तेषामपि कार्तज्ञं समर्प्य मम वचन कुसुमाञ्जलिं गुरुचरणयोः पदकमले समर्प्य विरमामि। हरये नमः। श्रीकृष्णार्पणमस्तु। भवान् डॉक्टर विजयेन्द्राचार्यवर्यः यादुपत्य व्याख्यानस्य विशेषतः विमर्शं कृतवान्। यादुपत्यं व्याख्यानं सप्तमस्कन्धपर्यन्तमेव उपलभ्यते। प्रतिस्कन्धम् एकैकः श्लोकः अनेन महोदयेन स्वीकृतः। कथं वा तत्र यादवाचार्यवर्यैः व्याख्यानं कृतम् इति अयमंशः सुष्ठु निरूपितः अस्ति। तत्र भागवतस्य मुख्यम् उद्देश्यम् एतदस्ति, सज्जनेषु भक्तेः उद्भावनं कर्तव्यम्। यथा भक्त्या सर्वे सज्जनाः भगवन्तं शरणं गच्छन्ति,
तादृशया रीत्या तत्र प्रयासः भगवता वेदव्यासेन कृतः अस्ति। तर्हि साधनेषु भक्तेः एव विशिष्टं स्थानम्, अपि च ज्ञानस्यापि। ज्ञानपूर्वकं कृतमेव कर्म अस्माकम् उद्धाराय भवति। अन्ते महोदयेन अयं विषयः सुष्ठु निरूपितः। सर्वेपि एवं चिन्तयन्ति, अयि भोः, अयम् अस्मिन् भारतदेशे उत्पन्नः अस्मि, यदि अहम् अन्येषु देशेषु उत्पन्नः स्याम्, इतः अपि धनिकः स्याम्, इतः अपि सुखी स्याम् इति सर्वेपि सर्वदा चिन्तयन्ति। किन्तु भागवतस्य एकं श्लोकम् उदाहृत्य अयं महोदयः प्रतिपादितवान्। अन्ये देशाः इति मा चिन्तयन्तु, महर्लोकोऽपि भारतदेशादपि अवरः एव भवति। भारतभूजयोवरः यत् लब्धं जन्म अस्माकं भारतदेशे तदेव जन्म अस्माकं पुण्यप्रदम्, अस्मात् संसारात् तारकमपि भवति इति अयमंशः तत्र यादवाचार्यैः यथा निरूपितं तथा अनेन महोदयेन सुष्ठु निरूपितमस्ति। अस्य महोदयस्य भागवत श्लोकानाम् उच्चारणे एव ज्ञायते श्रीमद्भागवते अस्य विदुषः कीदृशी गतिरस्ति। सः महोदयः उक्तवान्, अहं सर्वदा कर्णाटकभाषायाम् एव व्याख्यानं करोमि इति। सत्यं, सर्वेपि विद्वांसः एवमेव स्वस्वभाषास्वेव तेषां परिणितिः सर्वदा भविष्यति। तथापि भवादृशस्य विदुषः अयं विचारः न दुष्करः इति अहं चिन्तयामि। सर्वेपि अनायासेन सुखेन यथा भवान् कर्णाटकभाषायां वदति तदा श्रोतारः कीदृशम् आनन्दं समवाप्नुवन्ति, तादृशमेव आनन्दं संस्कृतभाषया सर्वेपि अनुभूतवन्तः इति अहं भावयामि। विदुषां कृते, विदुषां परिश्रमस्य कृते किं वा अस्माभिः दीयते? न किमपि। अन्ते केवलम् एका नमस्सुमाञ्जलिः केवलम् अस्माभिर्दीयते। तत्र नमस्कारशब्दस्य अयमेव अर्थः, अस्माकं पुरतः विद्यमानः विद्वान् ज्ञानी अस्ति, अस्मत्तः अपि सः उच्चतमः अस्ति, वयं ज्ञानेन अवराः स्मः इत्येव तस्य ज्ञापनम्। इदमेव नमस्कारस्य उद्देश्यमपि। अतः वयं सर्वेपि भवतां ज्ञानेन, भवतां व्याख्यानेन नितराम् उपकृताः। अस्य कार्यस्य कृते न किञ्चिदपि अस्माभिः दीयते। अस्माभिः यः नमस्कारः भक्तिपूर्वकः दीयते, तमेतं नमस्कारं स्वीकृत्य अस्मान् भवान् अनुगृह्णातु। उभाभ्यामपि पक्षतः भवतः चरणनलिनयोः साष्टाङ्गततीः समर्पयामि। एवं सर्वेभ्यः अपि श्रोतृभ्यः तेषां पक्षतश्च नितराम् अहं कार्तज्ञं धन्यवादांश्च विनिवेदयामि। एवमेव अस्माकं संस्थानेन ये कार्यक्रमाः सञ्चाल्यन्ते तेषु कार्यक्रमेषु भवतः आध्यक्षं, भवतः मार्गदर्शनं निरन्तरं भवेत् इति अहम् आशासे। भवान् अस्माकं श्रीचरणानां, गुरुवर्याणां, विश्वेशतीर्थ श्रीचरणानां प्रियः शिष्यः अन्तेवासी इति मम कृते महते मोदाय कल्पते। अतः भवच्चरणनलिनयोः पुनरेकवारम् अहं साष्टाङ्ग प्रणामान् धन्यवादांश्च समर्पयामि। अत्र महत्या संख्यया बहवः विद्वांसः, श्रोतारः अत्र समवेताः। समेषां तेषां श्रोतॄणां विदुषाञ्च चरणनलिनयोः साष्टाङ्गततीः अहं समर्पयामि। पुनः वयं सर्वे श्वः 3 पुनर्मिलामः। तत्तादृशेऽस्मिन् कार्यक्रमे भवतां समेषां पुनः अहं हार्दं स्वागतं व्याहरामि। अन्ते पुनः अहं
प्रतिदिनमिव निवेदयामि यत् सर्वानपि भागवत श्रवणाय प्रचोदयन्तु। संस्कृत भाषया ऐदं प्राथम्येन श्रीमद्भागवतस्य व्याख्यानम् अत्र प्रचलति। अतः सर्वेपि पुनः अधिकया संख्यया प्रविशन्तु, व्याख्यानस्य स्वारस्यम् अनुभवन्तु। भगवतः बादरायणस्य भवन्तः सर्वे कृपापात्राणि भवन्तु इति अहम् आशासे। अन्ते शान्तिमन्त्रम् अहं श्रावयामि, तेन च अस्य कार्यक्रमस्य समाप्तिर्भवति। सर्वेऽपि सुखिनः सन्तु, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्, मा कश्चित् दुःखभाग् भवेत्। जयतु संस्कृतं, जयतु भारतम्। सर्वेभ्यः नमो नमः। पुनः श्वः 3 सर्वे एवमेव समवेता भवेम। नमस्काराः। नमस्कारः प्रणम्यन्ते। सर्वेभ्यः नमस्कारः।